ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चार श्रीकृष्णाख्यं परं महाध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। एतावत्पर्यन्तं हेत्वाभासेषु स्वरूपासिद्धपर्यन्तं जातम्। अनन्तरमस्ति व्याप्यत्वासिद्धः इति तत् पश्यामः। सोपाधिको व्याप्यत्वा सिद्धः साध्य व्यापकत्वे सति साधना व्यापकत्वम् उपाधित्वं साध्य समानाधिकरणात्यन्ताभावाप्रतियोगित्वं साध्य व्यापकत्वं साधनवन्निष्ठात्यन्ताभावप्रतियोगित्वं साधना व्यापकत्वम् इति। इदानीं यथा वा एकः हेतुः दुष्टः नाम तत्र कश्चित् दोषः अस्ति इत्युपपादयितुं एतदतिरिच्य नाम प्रकृतहेतु प्रकृतसाध्यं प्रकृतपक्षं च अतिरिच्यापि अन्यदपि किञ्चित् स्वीकृत्य दोषः उपपादितः। यथा सत्प्रतिपक्षस्थले विरुद्ध नाम प्रतिहेतौ प्रकृतसाध्याभावव्याप्यत्वम् इत्येवं रीत्या यथा उक्तं तत् सदृशमस्ति तदेव इति न। तथा प्रकृतपक्षसाध्यहेतून् विहाय अन्यत् किञ्चित् आदायापि तेन सह अपि तत्सम्बन्धेनापि प्रकृतहेतौ दोषः उपपादयितुं शक्यते इति अत्र व्याप्यत्वासिद्धस्थले पश्यामः। सोपाधिकत्वम् इत्यत्र पश्यामः। तदेव यथा उच्यते व्याप्यत्वासिद्धिं दर्शयति सोपाधिक इति। सोपाधिकः नाम किम्? उपाधिना सहितः सोपाधिकः उपाधिसहितः इत्यर्थः। तर्हि उपाधिः इति यथा सत्प्रतिपक्षस्थले प्रतिहेतुः इति किञ्चित् अपेक्षते तद्वद् सोपाधिकस्थले उपाधिः इति किञ्चित् अपेक्षते। उपाधिर्नाम उपाधेः स्वरूपमुच्यते साध्यव्यापकत्वे सति साधनाव्यापकत्वम् उपाधित्वम् इति। नाम उपाधित्वेनाभिमतं साध्यव्यापकं भवेत् साधन अव्यापकं च भवेत्। इदानीं साध्यव्यापकत्वं नाम किं? व्यापकत्वम् एतावत्पर्यन्तं बहुधा श्रुतं। साध्य समानाधिकरण अत्यन्ताभावाप्रतियोगित्वम् इदं साध्यव्यापकत्वं भवति। अव्यापकत्वं नाम किं तर्हि इति चेत् तत्समानाधिकरण अत्यन्ताभावप्रतियोगित्वं प्रतियोगित्वमेव तत्र वक्तव्यम्। अप्रतियोगित्वम् इति न। तर्हि साधन अव्यापकत्वम् उच्यते। नाम साधन समानाधिकरण अत्यन्ताभावप्रतियोगित्वम् इदं द्वयं साध्यव्यापकत्वं साधन अव्यापकत्वम् इदं द्वयं यस्मिन् संभवति सः भवति उपाधिः इति। तेन च प्रकृतहेतौ व्यभिचरितत्वं ज्ञायते इति उच्यते। तत् कथम् इति चेत् वस्तुगत्या साध्यं साधनापेक्षया व्यापकं भवेत् साधनं च तुल्यवित्तिवेद्यतया साध्यव्याप्यं भवेत् इति नियमः। किन्तु मया वक्तव्यं यत् इदं साधनं प्रकृतसाधनं प्रकृतसाध्यस्य अव्याप्यम् इति वक्तव्यम्। तर्हि तत् मया कदाचित् उपाधिद्वारा अपि वक्तुं शक्यते। नाम उपाधेः स्वरूपं किं? साध्यापेक्षया व्यापकं नाम साध्यव्यापकं साधनं साधन अव्यापकं नाम साध्याधिकरणे विद्यमानं साधनाधिकरणे च अविद्यमानम् इति क्लृप्तम्। तर्हि यच्च इदानीम् उपाध्यव्याप्यत्वम् इदं हेतौ ज्ञायते अनेन। यथा साध्यव्यापकत्वम् उपाधौ चेत् उपाधिव्याप्यत्वम् अत्र ज्ञायते साध्ये ज्ञायते। इदानीं साधन अव्यापकत्वम् इति यदा उच्यते तर्हि उपाध्यव्याप्यत्वम् अपि अस्ति इति ज्ञायते। तर्हि उपाधिव्यभिचारी इति अर्थः तस्यैव अव्याप्यत्वं नाम। साधनाधिकरणवृत्ति अत्यन्ताभाव प्रतियोगित्वम् उपाधेश्चेत् उपाध्यभाववद् वृत्तित्वम् अस्य ज्ञायते। कस्य? साधनस्य नाम हेतोर् ज्ञायते। तर्हि उपाधिव्यभिचारी इति ज्ञायते। उपाधिव्यभिचारी हेतुः इति अनेन सिद्धम्। अनेन किमुच्यते?
उपाधिव्यभिचरितत्वात् प्रकृतहेतुः प्रकृतसाध्यव्यभिचारी अपि भवति। किमर्थं? यो यद्व्यापकव्यभिचारी सः तद्व्यभिचारी इति कश्चन नियमः। यः प्रकृतहेतुः यद्व्यापकव्यभिचारी, यत् नाम साध्यं, साध्यव्यापक उपाधिव्यभिचारी उपाध्यभाववद्वृत्तिः, सः तत् साध्यव्यभिचारी इति नाम इयमपि एका रीतिः प्रकृतहेतौ व्यभिचरितत्वम् उपपादयितुं। तत्र उपाधेः तत्र साहाय्यं स्वीकृत्य एवम् उच्यते इति अयं सारांशः सोपाधिकत्वस्य। तदेव इदानीं वक्ष्यति। साध्यव्यापकत्वे सति साध्यव्यापकत्वं दर्शयति साध्यसमानाधिकरणेति, साधना अव्यापकत्वं दर्शयति साधनवन्निष्ठेति। नाम साधनवन्निष्ठ अत्यन्ताभाव प्रतियोगित्वमिति। व्याप्यत्वासिद्धहेतुम् उदहरति। कुत्र इति चेत् यथा पर्वतो धूमवान् वह्नेः इत्यत्र। पर्वतो धूमवान् वह्नेः इत्यत्र धूमाभाववत् अयोगोलकवृत्तित्वं वह्नौ अस्ति इत्यतः वह्नौ व्यभिचरितत्वं ज्ञायते इति वक्तुं शक्यते। तथापि न केवलमेवं, यदा नाम अस्मिन् स्थले तु ज्ञायते यत् साध्याभावाधिकरणे हेतुरस्ति इति, कदाचित् नैव ज्ञायेत, तर्हि तदा तत्र दोषः अस्ति वा न वा इति कथम् इति चेत् उपाधिं किञ्चित् कञ्चन परीक्ष्य तदपि उपपादयितुं शक्यते। तर्हि धूमवान् वह्नेरित्यत्र आर्द्रेन्धन संयोगः उपाधिरित्युच्यते। आर्द्र इंधन संयोगः, आर्द्रता नाम जलसहितत्वं, तथा च जलसहित इंधनम्, इंधनस्य आर्द्रेन्धन संयोगः। आर्द्रेन्धन संयोगः एव नाम यत्र क्वापि वा धूमः यत्र दृश्यते तत्र आर्द्रेन्धनं किञ्चिदिव भवत्येव। नाम तत् इन्धनम् आर्द्रं भवेत्, तर्हि आर्द्रेन्धन संयोगवशादेव तत्र धूमः भवति इति सर्वत्र यत्र यत्र धूमः अस्ति तत्र इन्धनं यत् काष्ठविशेषं वा भवतु यत्किञ्चित् इन्धने आर्द्रता भवति चेत् धूमः भवति, तादृश आर्द्रता अधिकतया भवति चेत् अधिकः धूमः आगच्छति इति सुप्रसिद्धम्। तर्हि इदानीम् आर्द्रेन्धन संयोगे साध्यव्यापकत्वम् अस्ति वा न वा? प्रकृते साध्यं धूमः, हेतुः वह्निः। यत्र यत्र धूमः तत्र आर्द्रेन्धन संयोगः इति अस्ति। अतः उच्यते यत्र धूमस्तत्र आर्द्रेन्धन संयोगः इति साध्यव्यापकता अस्ति। यत्र वह्निः, प्रकृतेः हेतुः वह्निः, यत्र वह्निः तत्र आर्द्रेन्धन संयोगः इति नास्ति। किमर्थं? वह्न्यधिकरणम् अयोगोलकम्, अयोगोलके आर्द्रेन्धन संयोगो नास्ति, केवल वह्निर्विद्यते तत्र। यत्र वह्निस्तत्र आर्द्रेन्धन संयोग इति नास्ति, अयोगोलके आर्द्रेन्धन संयोगाभावात्। तर्हि आर्द्रेन्धन संयोगे धूमाधिकरणवृत्त्यत्यन्ताभाव अप्रतियोगित्वरूप साध्यव्यापकत्वं, वह्न्यधिकरणवृत्त्यत्यन्ताभाव प्रतियोगित्वरूपं साधनाव्यापकत्वम्, इदं द्वयमप्यागतम् आर्द्रेन्धन संयोगे। सो एवं साध्यव्यापकत्वे सति साधनाव्यापकत्वाद् आर्द्रेन्धन संयोग उपाधिः, सोपाधिकत्वाद् वह्निमत्वं व्याप्यत्वात् सिद्धम्। तर्हि ततेन प्रकृते कथं भवति इति अग्रे इदानीम् उच्यते। अत्र उपाधौ साध्यव्यापकत्वम् उपपादयति यत्रेति, यत्र धूमस्तत्र आर्द्रेन्धन संयोग इति। साधनाव्यापकत्वम् उपादयति यत्र वह्निः तत्र आर्द्रेन्धन संयोग इति नास्ति, अयोगोलके इति। प्रकृते धूमव्यापकत्वम् आर्द्रेन्धन संयोगे गृहीतं चेत् धूमे आर्द्रेन्धन संयोग व्याप्यत्वं गृह्यते, तुल्यवित्तिवेद्यतया पूर्वं मया उक्तम्। एवं वह्न्यव्याप्यत्वमपि आर्द्रेन्धन संयोगे गृहीतं चेत् वह्नौ तदव्याप्यत्वम् आर्द्रेन्धन संयोगाव्याप्यत्वं गृह्यते इति कृत्वा तदेव व्यभिचरितत्वं, नाम उपाध्यभाववद्वृत्तित्वम् इदमेव खलु व्यभिचरितत्वं नाम। तथा च उपाधिव्यभिचरितत्वं साधने गृहीतं चेत् उपाधिभूत आर्द्रेन्धन संयोग व्याप्य धूम व्यभिचरितत्वम् अपि गृह्यत एव। तथा च उपाधि व्यभिचरितत्वम्, उपाधिः कीदृशः? साध्यापेक्षया व्यापकः, तर्हि तादृश उपाधिव्यभिचरितत्वं यदि साधने गृहीतं चेत् उपाधेः व्याप्यं यत् साध्यं तद्व्यभिचरितत्वमपि गृह्यते। केन, कथं ज्ञायते? गृह्यते एव चेत् तत्र अनुमानप्रयोगः। अनुमानप्रकारश्च पूर्वानुमाने हेतुं पक्षीकृत्य उच्यते। वह्निः धूमव्यभिचारी, धूमव्यापक आर्द्रेन्धन संयोग व्यभिचरितत्वात् घटवत्। वह्निः धूमव्यभिचारी,
इदमेव खलु अपेक्षितं। वह्निः धूमव्यभिचारी इत्येव उपपादनीयं। तत्र हेतुरुच्यते धूमव्यापक आर्द्रेन्धनसंयोगव्यभिचरितत्वात् इति। घटवत् यो यद्व्यापकव्यभिचारी स सर्वोऽपि तद्व्यभिचारीति रीत्या बोध्यः। तर्हि एवं रीत्या यो यद्व्यापकव्यभिचारी स तद्व्यभिचारी इति प्रकृते मुख्यः अंशः। एवं प्रकारेण प्रकृतानुमान हेतुभूत पक्षे साध्य व्यभिचारोत्थापकतया। तर्हि किं जातम्? उपाधिज्ञानं साक्षात् किमपि अनुमितिं प्रति वा परामर्शं प्रति वा न प्रतिबन्धकं भवति। तथापि उपाधिज्ञानोत्तरं पूर्वोक्त अनुमानेन किं सिद्ध्यति? हेतौ साध्यव्यभिचरितत्वं सिद्ध्यति। तर्हि यदा व्यभिचरितत्वम् इदं ज्ञानं यदस्ति नाम उत्थापकतया व्यभिचार उत्थापकतया उपाधिज्ञानस्य कारणत्व प्रतिबन्धकत्वं व्याप्तिज्ञानप्रतिबन्धकत्वम् उच्यते। तदेव उच्यते। हेतुभूत पक्षे साध्यव्यभिचारोत्थापकतया हेतु तदेव दूषकत्वम् उपाधेः फलं तथा च धूमाभाववद्वृत्तित्वाभावरूप धूमाभाववदवृत्तित्व अभावरूप तदेव धूमाभाववदवृत्तित्वाभावो नाम धूमाभावद्वृत्तित्वम् इति वक्तुं शक्यते। रूप व्यभिचारे गृहीते वह्नौ धूमाभाववद् अवृत्तित्वरूप व्याप्तिज्ञानप्रतिबन्ध फलं। तर्हि परम्परया व्याप्तिज्ञानप्रतिबन्धः उपाधिज्ञानस्य फलं भवति इति उक्तम्। तर्हि अत्र आशंका भवेत्, तर्हि एवं रीत्या पिष्टपेषणन्यायेन किमर्थमुच्यते? तर्हि अनेन तु अन्तितो गत्वा व्यभिचारज्ञानमेव खलु अनेन सिद्ध्यति। तर्हि व्यभिचारे विशेषे एव अस्यापि अन्तर्भावः सम्भवति खलु। किमर्थमत्र सोपाधिकत्वम् इति किञ्चित् भिन्नतया अस्य परिगणना किमर्थं कृता? तत्र आदौ यत् साधारण अनुपसंहारित्वस्थले एव सोपाधिकत्वमपि उपादयितुं शक्यते खलु। किमर्थमत्र अतिरिक्ततया किमर्थमुच्यते? न च व्याप्यत्वासिद्धेः व्यभिचारादेव व्यभिचार अभेदः एव इति वाच्यम्। धूमाभाववद्वृत्तित्वेन व्यभिचारत्वम् इति भेदात्। तर्हि तत्र अत्र क्लेशः नाम भेदः अस्ति। व्यभिचार एव इति वक्तुं न शक्यते। किमर्थं? व्यभिचारः व्यभिचारत्वं नाम व्यभिचारस्य स्वरूपं किं? साध्याभाववद्वृत्तित्वं तथा च साध्याभावद्वृत्तित्वेन व्यभिचारः। किन्तु प्रकृते परंपरया एव व्यभिचारस्य ज्ञानं भवति इत्यतः अस्य च अनयोः भेदः अस्ति इत्यतः भिन्नतया अस्य परिगणनं युज्यत एव इति उच्यते। यस्य हेतोः तर्हि एतावता सोपाधिकत्वं व्याप्यत्वासिद्धम् इति जातम्। यस्य साध्याभावः प्रमाणान्तरेण अन्तिमः भवति बाधः इति। किं? यस्य साध्याभावः प्रमाणान्तरेण निश्चितः स बाधितः। नाम प्रकृतपक्षे प्रकृतसाध्यस्य अभावनिश्चयः केनचित् प्रमाणान्तरेण यदि भवति तर्हि सः भवति बाधः। नाम साध्याभावविशिष्टः पक्षः बाधः इति उच्यते। यथा वह्निः अनुष्णः पदार्थत्वात् जलवत्। वह्निः अनुष्णः, वह्निरुष्णः खलु भवति, किन्तु वह्निः अनुष्णः इति उच्यते पदार्थत्वात् इति किमपि हेतुः। तर्हि अत्र अनुष्णः नाम उष्णत्वाभावः, तदभावः साध्याभावः उष्णत्वरूपः। इदं चोष्णत्वं वह्नौ त्वगिन्द्रियेणैव गृह्यते। तर्हि अन्येन प्रमाणेन नाम इन्द्रियेण अत्र साध्याभावः गृह्यते इत्यतः अयं नाम साक्षात् अनुमितिप्रतिबन्धकम्। एवं खलु पक्षसाध्यवान् इति अनुमितिं प्रति पक्षसाध्याभावान् इति निश्चयः तद्वत्ता बुद्धं प्रति तदभाववत्ता निश्चयमुद्रया प्रतिबन्धकं भवत्येव इति कृत्वा अत्र यथा वह्निरनुष्णः पदार्थत्वात् जलवत् अत्र अनुष्णत्वं साध्यं तदभावः उष्णत्वं त्वाच प्रत्यक्षेण गृह्यत इति बोध्यम् इति। यस्य हेतोः साध्याभावः साध्यबाधः प्रमाणान्तरेण प्रत्यक्षप्रमाणेन पक्षे निर्णीतः सबाधितः इति उदाहरति यथेति। तथा च प्रात्यक्षिकसाध्याभावनिश्चये जाते साध्यानुमितिप्रतिबन्धः फलम् इति। तथा च बाधितसाध्यकत्वात् बाधितहेतुरुच्यते। तर्हि प्रकृतसाध्यस्य बाधात् पक्षे हेतुः बाधितः इति उच्यते। एकज्ञानविषयप्रकृतहेतुतावच्छेदकवत्वसम्बन्धेन इति पूर्वम् इत्युक्तं। तत्प्रकारेण सः हेतुः बाधितः इति उच्यते इति।
एवम् अनेन अनुमानपरिच्छेदस्य समाप्तिः। तदुत्तरं भवति उपमानपरिच्छेदः। तद्भवति उपमितिकरणम् उपमानं। तर्हि इदं तृतीयं प्रमाणम् उपमानमिति। उपमितिकरणम् उपमानं संज्ञा संज्ञसम्बन्धज्ञानम् उपमितिः तत्करणं सादृश्यज्ञानम्। संज्ञा संज्ञसम्बन्धज्ञानं संज्ञा संज्ञि इति किञ्चित् अस्ति अत्र। नाम संज्ञापदार्थः संज्ञी पदम् इत्यभिप्रायतम् अत्र। तथा च संज्ञा संज्ञसम्बन्धज्ञानं संज्ञा नाम पदपदार्थयोः सम्बन्धः भवति शक्तिः। तर्हि तज्ज्ञानं प्रकृते उपमितिः इति। नाम गवयः गवयपदवाच्यः इति प्रकृते अभिप्रेतम्। संज्ञा संज्ञसम्बन्धज्ञानम् उपमितिः तत्करणं सादृश्यज्ञानम् अतिदेशवाक्यार्थस्मरणं व्यापारः। तथा हि तथा च तत्र उच्यते कश्चित् गवय शब्दार्थम् अजानन् कश्चित् गवय शब्दार्थम् अजानन्। कश्चित् पुरुषः यः प्रायः ग्रामवासी नगरवासी गवयः इति पशुविशेषः यः गोसदृशः भवति अरण्येषु प्रायः भवति। गायल् इति हिन्दी भाषायाम् उच्यते। सः भवति गवयः नाम। तथा च गवयः कथं भवति किं नाम कः सः पदार्थः इति नैव जानाति। अजानन् कुतश्चित् आरण्यकपुरुषात् कञ्चन आरण्यकपुरुषं पृच्छति गवयः कीदृशः इति। कुतश्चित् आरण्यकपुरुषात् गोसदृशो गवयः इति श्रुत्वा सः वदति गोसदृशः यः पशुविशेषः सः गवयः इति वदति। तदनन्तरम् अयं यदा वा इति श्रुत्वा वनं गतः वनं गच्छति तत्र गोसदृशपिण्डं पश्यति। कथं वाक्यार्थं स्मरन् गोसदृशपिण्डं पश्यति। तर्हि गोसदृशपशुविशेषं दृष्ट्वा तस्य गोसदृशो गवयः इति अतिदेशवाक्यार्थस्मरणम् अतिदेशवाक्यार्थः वाक्यार्थस्मरणम् इत्युच्यते। नाम आरण्यकपुरुषेण उक्तं यत् गोसदृशो गवयः इति तत् स्मरति। तदनन्तरम् अयं गवयपदवाच्यः इति अयं गवयपदवाच्यः इति तस्य ज्ञानम् उत्पद्यते। इदमेव ज्ञानम् उपमितिरित्युच्यते इत्युपमितिरुत्पद्यते। तर्हि सादृश्यज्ञानं गोसदृशः गवयः इति सादृश्यज्ञानम् अत्र उपमानम्। अतिदेशवाक्यार्थस्मरणं नाम यदा सः गोसदृशपिण्डं पश्यति वने तदा तस्य यत् स्मरणं जायते अतिदेशवाक्यार्थस्य स्मरणं तत् स्मरणं भवति व्यापारः नाम परामर्शस्थानीयः। उपमितिः नाम अयं गवयपदवाच्यः इति तत्र उपमितेः स्वरूपम् उपमितिः फलम् इति अत्र कारणं भवति सादृश्यज्ञानं व्यापारः अतिदेशवाक्यार्थस्मरणम् उपमितिः कार्यम् इति। उपमानं लक्षयति उपमितिकरणमिति। उपमिति संज्ञा संज्ञीति संज्ञा नाम पदं संज्ञी नाम अर्थः। क्षम्यतां पूर्वं मया विपरीतमुक्तं। संज्ञा इति पदं संज्ञी इति पदार्थः। पदपदार्थयोः अर्थः तयोः सम्बन्धः यः अस्ति पदपदार्थयोः सम्बन्धः सः शक्तिरित्युच्यते। तथा च पदपदार्थसम्बन्धज्ञानम् उपमितिरित्यर्थः। उपमानं नाम अतिदेशवाक्यार्थज्ञानम् अतिदेशवाक्यार्थस्मरणं व्यापारः उपमितिः फलम्। गोसदृशो गवयपदवाच्यः इत्याकारकवाक्यात् गोसादृश्यावच्छिन्न विशेष्यक गवयपदवाच्यत्वप्रकारकं यत् ज्ञानं जायते अयं गवयपदवाच्यः इत्याकारकज्ञानं यज्जायते ज्ञानं जायते तदेव कारणम्। तदेव सादृश्यावच्छिन्न विशेष्यक गोसदृशो गवयपदवाच्यः गोसदृशः गवयपदवाच्यः इति कारणम् इति उच्यते। क्षम्यताम् गोसादृश्यावच्छिन्न विशेष्यक गोसदृशः गवयपदवाच्यः नाम गोसादृश्य विशिष्ट विशेष्यक गवयपदवाच्यत्वप्रकारक ज्ञानं यत् तत् सादृश्यज्ञानम् इति उच्यते तदेव कारणम्। अयं गवयपदवाच्यः इति ज्ञानम् उपमितिः इति। अनेन उपमानपरिच्छेदस्यापि समाप्तिः। तदुत्तरं शब्दः शब्दस्य स्थले इदं चतुर्थं प्रमाणमस्ति। आप्तवाक्यं शब्दः आप्तस्तु यथार्थवक्ता वाक्यं तु पदसमूहः इति। आप्तेति आप्तोच्चरितत्वे सति वाक्यत्वं लक्षणम् इति। नाम आप्तोच्चरितम् आप्तेन उच्चरितं यत् वाक्यं तत् लक्षणं। तर्हि तत्र द्वयम् आगतम् आप्तोच्चरितत्वं वाक्यत्वम्। इदं द्वयं यत्र विद्यते सः शब्दः इत्युच्यते। प्रमाणशब्दः इत्यभिप्रेतः। नाम यः कश्चन शब्दः नास्ति अपभ्रंशादयः अथवा
इत्यादिकं न प्रमाणं यतः प्रकृते प्रमाणानामेव निरूपणम् अस्ति अतः अत्र प्रामाणिकः प्रमाणरूपः शब्दः कीदृशः इति अत्र अभिप्रेतः अत एव उच्यते प्रमाणशब्दत्वं लक्ष्यतावच्छेदकम् इति प्रमाणशब्दत्वं लक्ष्यतावच्छेदकं नाम प्रमाणीभूतः शब्दः एव प्रकृते लक्ष्यत्वेन अभिप्रेतः इति ज्ञायते तर्हि अत्र द्वयमस्ति दलद्वयं तत्र वाक्यत्वमेवोच्यते चेत् वाक्यत्वमात्रोक्तौ अनाप्तोच्चरितवाक्ये अतिव्याप्तिरतः आप्तोच्चरितत्वनिवेशः अनाप्तोच्चरिते अप्रामाणिकपुरुषेणोच्चरिते अथवा अयथार्थज्ञान विशिष्टेनोच्चरिते वाक्ये अतिव्याप्तिः तस्य प्रमाणत्वं नेष्यते इत्यतः आप्तोच्चरितत्वमिति तावनाप्तोच्चरितत्वमात्रोक्तौ जबगडदशादावतिव्याप्तिरतो वाक्यत्वं जबगडदश इत्यादिषु वाक्यत्वं नास्ति प्रमाण नाम अर्थबोधकत्वम् इति तत्र किमपि नास्ति अतः तत्र नाभिप्रेतं प्रकृते तन्न लक्ष्यम् इत्यतः वाक्यत्वम् इति निवेशः तर्हि आप्तत्वं नाम किम् इति भवति आप्तस्तु यथार्थवक्ता तदेव उच्यते प्रयोगहेतुभूत यथार्थज्ञानवत्वम् आप्तत्वम् यथार्थज्ञानः पुरुषः आप्तः इति अभिप्रेतः तथा च प्रयोगहेतुभूत यथार्थज्ञानजन्य शब्दत्वमिति पर्यवसन्नार्थः अनेन लक्ष्य नाम परिशिष्ट नाम निष्कृष्टः अर्थः एवं लभ्यते इति वस्तुतस्तु पदज्ञानं करणं वृत्तिज्ञानसहकृतपदज्ञानजन्यपदार्थोपस्थितिर्व्यापारः वाक्यार्थज्ञानं शाब्दबोधः फलम् इति अत्र साक्षात् अत्र कथं शाब्दबोधो भवति इति उच्यते पदज्ञानं तत्र अपेक्षते न केवलं शब्देन न साक्षात् शाब्दबोधः नैव जायते शब्दज्ञानम् अपेक्षते अज्ञातेन शब्देन तत्र किमपि कार्यं न भवति इत्यतः इदं सर्वं ज्ञानकरणकमेव भवति अत्र नाम प्रत्यक्षातिरिक्तं सर्वमपि ज्ञानं ज्ञानकरणकमेव प्रमितिः तथा च तत्र पदज्ञानं भवति आदौ कारणं तेन पदार्थस्मृतिर्जायते तत्रापि पदार्थस्मृतौ पदज्ञानेन पदार्थस्मृतौ जननीयाया वृत्तिज्ञानम् इति किञ्चित् सहकारी अपेक्षते वृत्तिः नाम शक्तिः लक्षणा इदम् अन्यतरत् अत्र अन्यतरद् यद्भवति तत् वृत्तिरित्युच्यते तथा च वृत्तिज्ञानेन वृत्तिज्ञानसहकारेण पदज्ञानेन पदार्थोपस्थितिर्जायते तादृशपदार्थोपस्थित्यनन्तरं यः उपस्थितानां पदार्थानाम् अन्वयविषयकः भवति बोधः सः शाब्दबोधः इत्युच्यते तदेव च प्रकृते कार्यं शब्दज्ञानस्य कार्यं भवति शाब्दबोधः इति तदेव अत्र उक्तं वृत्तिर्नाम किम् इति चेत् वृत्तिर्नाम शक्तिलक्षण अन्यतररूपा वृत्तिः इति तर्हि जातं तदनन्तरं वाक्यस्य लक्षणमुच्यते वाक्यन्तु पदसमूहः इति वाक्यन्तु पदसमूहः यथा गामानयेति पदसमूहः इति तर्हि पदसमूहः इत्युक्तं तर्हि तत्र पदं नाम किमिति ज्ञातव्यं तर्हि किं नाम पदं शक्तं पदं शक्तिविशिष्टं पदम् इति उच्यते पदस्य लक्षणमाह शक्तमिति तर्हि शक्तिर्नाम का अस्मात् पदादयमर्थो बोद्धव्य इति ईश्वर संकेतः शक्तिः अस्मात् पदात् अयमर्थो बोद्धव्यः इति या ईश्वर इच्छा भवति ईश्वरेच्छा सा शक्तिरित्युच्यते शक्तिस्वरूपमाह अस्मादिति घटपदादिजन्य बोध विषयत्व प्रकारक ईश्वर संकेतः घटपदात् घटो बोद्धव्यः तर्हि घट विशेष्यक घटपदजन्य बोध विषयत्व बोध प्रकारत्व बोध विषयत्व प्रकारता प्रकारिकाया इच्छा सा संकेतः इति ईश्वरे च सा शक्तिरिति वा उच्यते ईश्वर संकेतो नाम ईश्वरेच्छा सैव शक्तिरित्युच्यते घटपटात् घटो बोद्धव्यः पटपदात् पटो बोद्धव्यः इत्यादि रूपा शक्ति निरूपकत्वमेव इदमेव शक्ति विशिष्टत्वं शक्तं नाम शक्ति विशिष्टं वैशिष्ट्यं केन संबंधेन निरूपकता इति इदं अयं परंपरा संबंधः निरूपकता इति शक्ति निरूपकत्वमेव पदे शक्तत्वं विषयता संबंधेन शक्ति आश्रयत्वं शक्यत्वम् इदानीं शक्तत्वं पदे चेत् पदार्थे किं शक्यत्वं भवति
किमर्थं द्वयमपि इच्छायां विषयः किमर्थं घटपदात् घटो बोद्धव्यः घटपदार्थो बोद्धव्यः इत्यर्थः तर्हि ईश्वरेच्छायां घटपदार्थः घटपदं द्वयमपि विषयः घटपदे तु शक्तेः इच्छा निरूपकत्वं भवति अत्र तु विषयतासम्बन्धेन शक्ति आश्रयत्वम् इति वक्तुं शक्यते अनयोः सम्बन्धे भेदः आश्रयतासम्बन्धः तत्र च निरूपकतासम्बन्धः इति तर्हि शक्ति आश्रयत्वं शक्यत्वं शक्ति निरूपकत्वं शक्तत्वं शक्तत्वं च पदे शक्यत्वं च पदार्थे तर्हि लक्षण वृत्तिः नाम शक्तिलक्षण अन्यतर रूपा इत्युक्तं तत्र शक्य संबंधः शक्यः यः पदार्थः तत् संबंधः लक्षणा इति उच्यते इयञ्च लक्षणा पुनः द्विविधा गौणी मुख्या चेति गौणी मुख्या इति यथा गौणी नाम सादृश्य विशिष्टे लक्षणा गौणी लक्षणा नाम सादृश्य विशिष्टे लक्षणा गौणी इति उच्यते यथा सिंहो माणवकः नाम सिंहो माणवकः नाम कश्चन माणवकः नाम बालः सिंहसदृशः नाम सिंहस्य यादृशं शौर्यं तादृशं शौर्यम् अस्मिन् बाले अस्ति इति अभिप्रेतं तत्र यथा तत्र सिंहो माणवकः किन्तु वस्तुतः सिंहः माणवकः नैव भवितुमर्हति कदाचित् तथापि तथा प्रयोगः कथम् इति चेत् तत्र सादृश्यं सिंहसादृश्यं माणवके अभिप्रेतम् इत्यर्थः तर्हि तत्र सिंहपदस्य सिंहसादृश्य विशिष्टे लक्षणा इयं गौणी लक्षणा सादृश्य विशिष्टे लक्षणा सिंहसादृश्य विशिष्टे लक्षणा तर्हि सिंहसदृशा भिन्नः माणवकः इति तत्र बोधो भवति मुख्या पुनः त्रिविधा जहल्लक्षणा अजहल्लक्षणा जहदजहल्लक्षणा चेति इतः प्रभृति श्वः क्षम्यताम् अग्रिमव्याख्याने जहल्लक्षणा अजहल्लक्षणा इति किञ्चित् विविच्य भविष्यति तर्हि अत्रैव समापयामः पुनः अग्रिम स्थिरवासरे चतुर्वादने मिलामः नमस्कारः।